नारायण नारायण। बोले श्री लक्ष्मी नारायण भगवान की जय। ओम चंद्रमा मनसो जात चक्षो सूरजो अजायत श्रोत्राद्वायुश्च प्राणसमुखादग्निरजायत श्रीशते लक्ष्मी शपथन्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातम् ईशनिगाढा मोमयिघाड सर्वलोकं मयिघाड। हरि ओम शांति शांति शांति। हरि ओम तद्विष्णो परमं पदं सदा पश्यन्ति सूरया दिवीव चक्षुराततं तद्विप्रासो विमन्वयो जाग्रीवांशयशमिन्दते विष्णोर्यत्परमं पदं पर्याप्तानन्तराय सर्वयस्तमोतिरातं मूर्तं हरभवति सर्वस्याप्त्यै सर्वस्य जीत्यै सर्वमेव तेनाप्नोति सर्वं जयति। हरि ओम शांति शांति शांति। ओम सुगंधवल्ली शतपत्र जाते सुवर्ण चंपा वकुलोद्भवाने ज्ञान देवी समयार्पितानि प्रभो हरे श्री तुलसी दलाने श्री माधवांग्रिजलय द्वयनीत सेवा प्रेमाभिलाष्य परां कुशपाद भक्तं कामादिदोष हरमात्मपदासुतानां रामानुजं यतिपतिं प्रणमामि मूर्धना। श्रीनगर्या महापुण्यां तां परिणयूतरे तटे श्री मूलधामिनी सदगोपाय मंगलम नित्य श्री नित्यमंगलम। हरि ओम केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। यज्ञनारायणाय नमः। श्रीरामाय नमः। रामभद्राय नमः। रामचंद्राय नमः। शाश्वताय नमः। राजीवलोचनाय नमः। श्रीमते नमः। राजेंद्राय नमः। रघुपुंगवाय नमः। जानकी वल्लभाय नमः। जयत्राय नमः। जितामित्राय नमः। जनार्दनाय नमः। विश्वामित्र प्रियाय नमः। श्री कृष्णाय नमः। कमलानाथाय नमः। वसुदेवात्मजाय नमः। सनातनाय नमः। अव्यक्ताय नमः। लीलामानस विग्रहाय नमः। श्रीवत्स कौस्तुधराय नमः। हरये नमः। परमात्मने नमः। लक्ष्मी नारायणाय नमः। लक्ष्मी वैकुंठनाथाय नमः। लक्ष्मी वेंकटेशाय नमः। लक्ष्मी नरसिंहाय नमः। लक्ष्मी हयग्रीवाय नमः। लक्ष्मी वटुकवामनाय नमः। लक्ष्मी गजेंद्रमोक्षाय नमः। तुलसी सालग्रामाय नमः। गोदा रंगनाथाय नमः। सीतारामचंद्राय नमः। राधा कृष्णाय नमः। बद्री विशालाय नमः। मुक्ति नारायणाय नमः। भरतराजाय नमः। जगन्नाथाय नमः। यज्ञनारायणाय नमः। आदिकेशवाय नमः। श्री वेदाय नमः। श्रीमद् वाल्मीकि रामायणाय नमः। श्रीमद् भागवत महापुराणाय नमः। विष्णु पुराणाय नमः। भगवद गीताय नमः। रामचरितमानसाय नमः। वैदिक सनातन सदग्रंथाय नमः। वैदिक सनातन सद्धर्माय नमः। वैदिक सनातन सदयाचार्याय नमः। अस्मद् गुरुभ्यो नमः। अस्मद् परम गुरुभ्यो नमः। अस्मद् सर्व गुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्री परांकुशदासाय नमः। श्रीमद् यामुनमुने नमः। राममिश्राय नमः। पुनरीकाक्षाय नमः। श्रीमन्नाथ मुने नमः। श्रीमते सरगोपाय नमः। श्रीमते विश्वक्सेनाय नमः। श्रियै नमः। श्रीधराय नमः। श्री प्रतिवाद भयंकर महागुरवे नमः। अनंताचार्य गाधी स्वामी नमः। परमाचार्य रामकृष्णाय नमः। ओम विश्ववन जगदाचार्य। श्रीमद् विश्वक्सेनाचार्य अस्मदाचार्य पूज्य गुरुदेव श्री त्रिदंडी स्वामिने नमः। ओम श्रीयै नमः, अमृतो भवायै नमः, कमलायै नमः, सौंदर्यै नमः, विष्णुपत्न्यै नमः, वैष्णव्यै नमः, परारोहायै नमः, हरिवल्लभायै नमः, सारिगणयै नमः, देवदेकायै नमः, लोकसुंदर्यै नमः, ओम महालक्ष्म्यै नमः, ओम महालक्ष्म्यै नमः, ओम नृतवाद्यादि गीतादि पुराण पठनादिभि राजोपचारे सकलै संतुष्टो भव राघव, संतुष्टो भव माधव, संतुष्टा भव माधवी, संतुष्टो भव देशिक, संतुष्टो भवयाचार्य, संतुष्टो भवयाचार्य। मकरार के गुरु दर से तिरते चैत्र देवने सीधाश्रमे समजातं लक्ष्मी नारायणं भजे। मकरार के गुरु दर से तिरते चैत्र देवने सीधाश्रमे समजातं लक्ष्मी नारायणं भजे। श्रीकांताय देवाय कल्याण निवर्तिनां श्री वैकुंठ निवासाय श्रीनिवासाय मंगलम। लक्ष्मी से विभ्रमालोल शुभ्रो विभ्रम चक्षुषे चक्षुषे सर्वलोकानां वेंकटेशाय मंगलम। श्री वैकुंठ विरक्ताय स्वामी पुष्करणी तटे रमया रममाणाय वेंकटेशाय मंगलम। आजन्मना गुणसमुद्यात् अस्तन्या विलासिने श्री सानव पुष्टाय सर्गोपाय मंगलम। कुरेश गुरुकानाथ दाशरथ्यादिदेशिकै चक्षिष्यावर्तिने तस्मै यतिराजाय मंगलम। मंगलाशासन परमदाचार्यो पुरोगमै सर्वैश्वपुरवाराचार्य सत्कृतायास्तु मंगलम, सत्कृतायास्तु मंगलम। सर्वदेश दिशा काले शौर्यात् पराक्रमा रामानुजार्य देव्याज्ञा वरदताम वरदताम। रामानुजार्य देव्याज्ञा प्रतिवासुरमुज्ज्वला दिगंत व्यापिने भूयात् साई लोकहितैषिणे। श्रीमन्न श्रीरंग श्रीमनभद्रवामनुदिनं संवरदय। श्रीमन्न श्रीरंग श्रीमनभद्रवामनुदिनं संवरदय। नमः श्रीशैलनाथाय कुंती नगर जन्मने प्रसाद लब्ध परम प्राप्य कैङ्कर्यशालिने श्रीशैले सदया पात्रं देवक्त्याद्गुणार्णवं यतीन्द्र प्रवणं वन्दे रमया मातरं मुनिं। लक्ष्मीनाथ समारम्भां नाथयामुनिमध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्परां। यो नित्यमच्युतपदाम्बुजयुग्मरुग्मं व्यामोहतस्तराणि तृणाय मेने। अस्मद्गुरोर्भगवतो सदैकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये। माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आदर्शनय कुलपतेर्वकुलाभिरामं श्रीमद्वदङ्घ्रिजुगलं प्रणमामि मूर्धना। भूतं सरस्मदावयभट्टनाथं श्रीभक्तिसारकुलशेखरयोगिवान् भक्ताङ्गिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं। गुरुमुखमनधीत्य प्राह वेदानशेषान् नरपति परिक्लेप्तं शुल्कमादातु कामः। आगे बढ़िए बाबू, ए बाबू किनारे बढ़िए। आसनं वाहनं वेदात्मा वियोगेश्वरो जवनिका माया जगन मोहिनी ब्रह्मेशादिसुर प्रजसदैतस् त्वत्तासदासीगण श्रीरीते वचनामते भगवते ब्रूम कथं त्वामयम् आकारत्रय संपन्नाम अरविंद निवासिनीं अशेष जगदीशित्रीं वंदे वरदवल्लभां। कमलाकुजनादं सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेशं प्रयच्छ प्रयच्छ। अज्ञानिना मया दोषान् शेषां वेदानरे समस्वतं समस्वतं शेषशैलशिखामणे। ईशानां जगदोष वेङ्कटपदे विष्णो परां प्रेयसि तद्वक्षस्थलनीतवासरसिकां तच्छान्ति संवरदे। पद्मालङ्कृतपाणिपल्लवजिवां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं वन्दे जगन्मातरं। मन्दाकिनी शल्यसेकपदारविन्दं दिव्याब्जचक्रसुखदाब्जकरारविन्दं ब्रह्मेश शेषविजगे सुसमरचिताङ्गं। सीताश्रमस्तमनिशं भगवन्तमीडे बौद्धान्धकार परिहार दिवाकराय श्रीवैष्णवामुनिपूर्णनिशाकराय अद्वैतवादिकरियुतमृगाधिपाय तस्मै नमः सततं यदि पुङ्गवाय। त्रिदण्डहस्तं सिद्धयज्ञसूत्रं काषाय वस्त्रं रसदूर्धपुण्ड्रं रथाङ्गशङ्खाङ्कितबाहुमूलं रामानुजार्यं शरणं प्रपद्ये। श्रीवत्सवंशकलशोदधिपूर्णचन्द्रं श्रीकृष्णसूरिपदपङ्कजभृङ्गराजं श्रीरङ्गवेङ्कटगुरुतमलब्धबोधं भक्त्या भजामि गुरुवरजमनन्तसूरि। काषायं यज्ञसूत्रं शुचिवपुषि तथा चोर्धपुण्ड्रं सबाले यस्यास्ते दक्षहस्ते कलिकुमतिगिरीन्द्रेन्द्रवज्रं त्रिदण्डं संसाराग्नि प्रशान्त्यै वृतजलममलं दारुपात्रं पवित्रं श्रीविश्वक्सेन सूरे पदकमलजुगं श्रीयशेषं श्रयामि। अमरनाथ सूत्र श्री त्रिदंडी स्वामी जी महाराज की।